वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य फल्गुन बहुल पंचम्याः आदिवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य मार्च द्वादश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिगल्पुला, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। ऑस्ट्रेलियायां गतदिनद्वयात् अभिभूतायाः 93,200 मिलीमीटर्स अतिवृष्टेः कारणात् ह्यः उत्पन्नेन जलौघेन अनेकानि गृहाणि निमज्जितानि अभवन्। तस्मात् अधिकारिणः क्वीन्सलैंड प्रदेशे अत्यवसर परिस्थितिं प्रकटितवन्तः। तथैव एषा वृष्टिः आगामी दिनद्वयं यावत् अनुवर्तते इति पर्यावरणशाखा ह्यः सूचितवती। करोना काले भारत देशः प्रपंचस्य सार्धैकशत देशेभ्यः औषधानि प्रेषितवान्। यद्यपि औषधानाम् आवश्यकता अधिका आसीत् तथापि औषधमूल्यानि न वर्धितवन्तः। विविध दीन देशेभ्यः करोना सूच्यौषधानि वैद्यपरिकराणि च समर्पितवन्तः आस्म इति च केन्द्रारोग्यशाखा मंत्री मनसुख मांडविया महोदय ह्यः एकस्याम् अंतर्राष्ट्रीय संगोष्ठ्याम् सूचितवान्। भारतस्य इन्फोसिस कर्मागारस्य अधिनेतुः नारायणमूर्ति महोदयस्य धर्मपत्नी सुधामूर्ति महोदया ह्यः तिरुवनन्तपुरे अट्टक्कल भगवती आलये एका सामान्य महिला रूपेण पोंगल उत्सवे भागं गृहीत्वा सर्वाभिः महिलाभिः सह पोंगल निर्माय देव्यै नैवेद्यं समर्प्य भक्तेभ्यः प्रसाद वितरणं कृतवती इति। निर्वाचनेषु मतदानकर्तॄणां संख्याम् अभिवर्धयितुं दिव्यांगेभ्यः अशीत्यधिकवयस्केभ्यः वृद्धेभ्यः च गृहतः एव मतदानं कर्तुं विनूतनविधानम् आनेतुं निर्वाचनसञ्चालनसमितिः विचिन्तयति। आंध्र प्रदेशस्य अरसवल्ली पुण्यक्षेत्रे श्री सूर्यनारायण स्वामी परह्यः प्रातः सूर्यकिरणैः प्रायः 6 निमेषाः यावत् शोभायमानः आसीत्। भक्ताः अधिकसंख्यया एतत् अद्भुत दृश्यं संवीक्ष्य अमितानन्दं प्राप्तवन्तः आसन्। तेलंगाणायाः नारायणपेट जनपदे 1,000 एकड़ भूम्यां आगामी 24,000 वर्षाभ्यंतरे कामधेनु विश्वविद्यालयं निर्मातुं हम्पी पीठाधिपतिः श्री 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 विद्यारण्य भारती स्वामी महोदयः ह्यः निर्णयं स्वीकृतवान्। तेलंगाणायाः भाग्यनगरस्य कारवान श्री सरस्वती शिशु मंदिरे अस्य मासस्य प्रथम दिनांकात् संस्कृत भारत्याः भाग्यनगर विभाग संयोजकेन राजीव गजरे नाम शिक्षकेन संचालितस्य 10 दिन संस्कृत शिबिरस्य समारोप कार्यक्रमः ह्यः वैभवेन संचालितः। विद्यापीठस्य भाग्यनगर विभाग संयोजक गंगाधर महोदयस्य अध्यक्षत्वे संचालिते अस्मिन् कार्यक्रमे संस्कृत वार्ता संपादकः सामल मोहनः मुख्यातिथि रूपेण संस्कृत भारत्याः प्रांत कार्यदर्शी श्रीमान एवी नरसिंहराव महोदयः प्रधान वक्तृ रूपेण भागं गृहीत्वा छात्रान् उद्बोधितवन्तौ आस्ताम्। इति वार्ताः। अद्यतनं सुभाषितम्।
परद्रव्येष्वभिध्यानं मनसानिष्टचिन्तनं वितथाभिनिवेशश्च मानसं त्रिविधं स्मृतम्। भावः परेषां द्रव्येषु आसक्तिः, स्वमनसि परेषां विषये अनिष्टचिन्तनम्, मिथ्यानिश्चयम् इत्यादीनि त्रीणि मानसिकपापानि इति।